प्रियमित्राणि नमस्कारः। द्वादशकक्ष्यायाः ऋतिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं चतुर्थपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति दूरदृष्टिः फलप्रदा इति। प्रथमभागे वयं पठितवन्तः यत् मत्स्यजीविनः मत्स्यान् ग्रहीतुं प्रातःकाले आगमनस्य निश्चयं कुर्वन्ति। अग्रे किं भवति पश्यामः। अग्रिमं वाक्यं पठामः। तेषां तत् कुलिशपातोपमं वचः समाकर्ण्य अनागतविधाता सर्वान् मत्स्यान् आहूय इदम् अवदत्। अहो, श्रुतं भवद्भिः यत् मत्स्यजीविभिः अभिहितं तद् रात्रावपि गम्यतां किञ्चित् निकटं सरः। उक्तं च। शब्दार्थान् भावं च अवगच्छामः। तेषाम् इत्यत्र तद् इति दकारान्तः पुंलिङ्ग सर्वनाम शब्दः षष्ठी विभक्तिः बहुवचनं च अस्ति। मत्स्यजीविनाम् इति भावः। तत् इत्यत्र तद् इति दकारान्तः नपुंसकलिङ्ग सर्वनाम शब्दः द्वितीया विभक्तिः एकवचनं च वर्तते। कुलिशपातोपमम् इत्यत्र कुलिशस्य पातेन उपमा यस्य तत् इति बहुव्रीहि समासः वज्रपात समानम् इति भावः। वचः इत्यत्र वचस् इति सकारान्तः नपुंसकलिङ्ग शब्दः द्वितीया विभक्तिः एकवचनम् इत्युक्ते वाणीम् अथवा वचनम्। समाकर्ण्य इत्यत्र सम् आ इति उपसर्गौ कर्ण धातुः ल्यप् प्रत्ययः चास्ति। श्रुत्वा इति भावः। सर्वान् इत्यत्र सर्व इति अकारान्तः पुंलिङ्ग सर्वनाम शब्दः द्वितीया विभक्तिः बहुवचनं चास्ति। मत्स्यान् इत्यत्र मत्स्य इति अकारान्त पुंलिङ्ग शब्दः द्वितीया विभक्तिः बहुवचनं विद्यते। आहूय इत्यत्र आ उपसर्गः ह्वे धातुः ल्यप् प्रत्ययः च वर्तते। आह्वानं कृत्वा इति भावः। इदम् इत्यत्र इदम् इति मकारान्तः नपुंसकलिङ्ग सर्वनाम शब्दः द्वितीया विभक्तिः एकवचनं चास्ति। एतत् इति भावः। अवदत् इत्यत्र वद् धातुः लङ् लकारः प्रथमपुरुषः एकवचनम्। उक्तवान् इति भावः। श्रुतम् इत्यत्र श्रु धातुः क्त प्रत्ययः श्रवणं कृतम् इति भावः। भवद्भिः इत्यत्र भवत् इति तकारान्तः सर्वनाम शब्दः तृतीया विभक्तिः बहुवचनम् अर्थात् अनागत विधाता प्रत्युत्पन्नमतिः यद् भविष्यः च इति एतेषां द्वारा इति आशयः। अभिहितम् इत्यत्र अभि उपसर्गः धा धातुः क्त प्रत्ययः अभिहित इति अकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कथितम् इति अर्थः। तद् इति अव्ययत्वेन प्रयोगः। तर्हि इति भावः। रात्रावपि इत्यत्र रात्रौ अपि इति विच्छेदः। अत्र अयादिसन्धिः अस्ति। गम्यताम् इत्यत्र गम् धातुः यक् प्रत्ययः लोट् लकारः प्रथमपुरुषः एकवचनं च वर्तते। गन्तव्यम् इति भावः। किञ्चित् इति अव्ययपदम्। निकटम् इत्यत्र निकट इति अकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् समीपम्। सरः इत्यत्र सरस् इति सकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। सरोवरः तडागः
जलाशयः इति। अधुना अवबोधनं कुर्मः। अवदत् अर्थात् उक्तवान्। कः अवदत्? अनागत विधाता अवदत्। अनागत विधाता कान् आहूय अवदत्? अनागत विधाता सर्वान् मत्स्यान् आहूय अवदत्। अनागत विधाता किं समाकर्ण्य अर्थात् श्रुत्वा सर्वान् मत्स्यान् आहूय अवदत्? अनागत विधाता कुलेशपातोपमम् अर्थात वज्रपात समानं वचः समाकर्ण्य सर्वान् मत्स्यान् आहूय अवदत्। अनागत विधाता कुलेशपातोपमं वचः समाकर्ण्य सर्वान् मत्स्यान् आहूय किम् अवदत्? अनागत विधाता कुलेशपातोपमं वचः समाकर्ण्य सर्वान् मत्स्यान् आहूय अहो श्रुतं भवद्भिः यत् मत्स्यजीविभिः अभिहितम् इति अवदत्। अतः अस्माभिः मत्स्यैः रात्रावपि किञ्चित् निकटं सरः गन्तव्यम्। अधुना वयं श्लोकं पठामः। अशक्तैर्बलिनः शत्रोः कर्तव्यं प्रपलायनम् आश्रितव्योऽथवा दुर्गः नान्या तेषां गतिर्भवेत्। श्लोकस्य पदच्छेदः अस्ति अशक्तैः बलिनः शत्रोः कर्तव्यं प्रपलायनम् आश्रितव्यः अथवा दुर्गः न अन्या तेषां गतिः भवेत्। श्लोकस्य अन्वयं पश्यामः। अशक्तैः बलिनः शत्रोः पलायनं कर्तव्यम् अथवा दुर्गः आश्रितव्यः तेषाम् अन्या गतिः न भवेत्। अधुना शब्दार्थान् भावं च अवगच्छामः। अशक्तैः न शक्तैः इति अशक्तैः नः समासः। शक्त इत्यत्र शक् धातुः क्त प्रत्ययः अशक्तैः इत्यत्र अशक्त इति अकारान्त पुंलिङ्ग शब्दः तृतीया विभक्तिः बहुवचनम् असमर्थैः इति भावः। बलिनः इत्यत्र बलिन् इति नकारान्तः पुंलिङ्ग शब्दः षष्ठी विभक्तिः एकवचनं वर्तते। बलयुक्तानाम् अथवा बलवताम्। शत्रोः इत्यत्र शत्रु इति उकारान्त पुंलिङ्ग शब्दः षष्ठी विभक्तिः एकवचनं वर्तते। कर्तव्यम् इत्यत्र कृ धातुः तव्यत् प्रत्ययः कर्तव्य इति अकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनं करणीयम् इति भावः। प्रपलायनम् इत्यत्र प्र परा उपसर्गौ अय धातुः ल्युट् प्रत्ययः धावनम् इति भावः। आश्रितव्यः इत्यत्र आ उपसर्गः श्री धातुः तव्यत् प्रत्ययः आश्रयः स्वीकरणीयः इति भावः। अथवा इति अव्ययपदम्। दुर्गः इत्यत्र दुर्ग इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनं स्थानम् इति आशयः। न इति अव्ययपदम् निषेधार्थकः। अन्या इत्यत्र अन्या इति आकारान्तः स्त्रीलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनं द्वितीया अपरा इति भावः। तेषाम् इत्यत्र तद् इति दकारान्त पुंलिङ्ग सर्वनाम शब्दः षष्ठी विभक्तिः बहुवचनम् अशक्तानाम् अथवा दुर्बलानाम् इति भावः। गतिः इत्यत्र गति इति इकारान्तः स्त्रीलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् परिणतिः इति भावः। भवेत् इत्यत्र भूधातुः विधिलिङ् लकारः प्रथमपुरुषः एकवचनं स्यात् इति भावः। अधुना अवबोधनं पश्यामः। आश्रितव्यः
अर्थात आश्रयः स्वीकरणीयः। कः आश्रितव्यः? दुर्गः आश्रितव्यः। कैः दुर्गः आश्रितव्यः? अशक्तैः दुर्गः आश्रितव्यः। कैः पलायनं करणीयम्? अशक्तैः पलायनं करणीयम्। अशक्तैः केषां कारणात् दुर्गः आश्रितव्यः अथवा पलायनं करणीयम्? अशक्तैः बलयुक्त शत्रूणां कारणात् दुर्गः आश्रितव्यः अथवा पलायनं करणीयम्। अशक्तैः किमर्थं दुर्गः आश्रितव्यः अथवा पलायनं करणीयम्? यतोहि बलयुक्त शत्रूणां कारणात् अशक्ताः नष्टाः भविष्यन्ति। अशक्तानाम् अन्यागतिः नास्ति। अतः अशक्तैः दुर्गः आश्रितव्यः अथवा पलायनं करणीयम्। अग्रिमं वाक्यं पठामः। तन्नूनं प्रभातसमये मत्स्यजीविनः अत्र समागत्य मत्स्यसंक्षयं करिष्यन्ति। तन्न युक्तं साम्प्रतं क्षणमप्यत्र अवस्थातुम्। अधुना वयं शब्दार्थान् अवगच्छामः। तन्नूनम् इत्यत्र तत् नूनम् इति विच्छेदः, निश्चयेन इति भावः। प्रभातसमये इत्यत्र प्रभातसमय इति अकारान्त पुंलिङ्ग शब्दः, सप्तमी विभक्तिः, एकवचनं। प्रभातकाले इति अर्थः। मत्स्यजीविनः इत्यत्र मत्स्यजीविन् इति नकारान्त पुंलिङ्ग शब्दः, प्रथमा विभक्तिः, बहुवचनम् अस्ति। अर्थात् ये मत्स्यैः जीविकोपार्जनं कुर्वन्ति इति भावः। अत्र इति अस्मिन् स्थाने इत्यर्थे प्रयुक्तम् अव्ययपदम्। समागत्य इत्यत्र सम् आ इति उपसर्गौ गम् धातुः ल्यप् प्रत्ययः आगमनं कृत्वा इति भावः। मत्स्यसंक्षयम् अत्र मत्स्यानां संक्षयः इति विग्रहः, षष्ठी तत्पुरुष समासः। मत्स्यसंक्षय इति अकारान्त पुंलिङ्ग शब्दः, द्वितीया विभक्तिः, एकवचनं चास्ति। मत्स्यानां विनाशम् इत्यर्थः। करिष्यन्ति इत्यत्र कृ धातुः लृट् लकारः प्रथमपुरुषः बहुवचनं वर्तते। तन्न इत्यत्र तत् न इति विच्छेदः। युक्तम् इत्यत्र युक्त इति अकारान्तः नपुंसकलिङ्ग शब्दः, प्रथमा विभक्तिः, एकवचनं चास्ति। अर्थात् समीचीनम् अथवा उचितम् इति भावः। साम्प्रतम् इति अव्ययपदं वर्तते। अर्थात् अधुना अथवा सम्प्रति। क्षणमप्यत्र इत्यत्र क्षणमपि अत्र इति विच्छेदः। अत्र यण् सन्धिः अस्ति। एकं क्षणम् अपि इति भावः। अवस्थातुम् इत्यत्र अव उपसर्गः, स्था धातुः, तुमुन् प्रत्ययः च अस्ति। निवासं कर्तुम् इत्याशयः। अधुना अवबोधनं कुर्मः। के करिष्यन्ति? मत्स्यजीविनः करिष्यन्ति। मत्स्यजीविनः किं करिष्यन्ति? मत्स्यजीविनः मत्स्यसंक्षयम् अर्थात् मत्स्यानां नाशनं करिष्यन्ति। मत्स्यजीविनः कदा मत्स्यसंक्षयं करिष्यन्ति? मत्स्यजीविनः प्रभातसमये मत्स्यसंक्षयं करिष्यन्ति। मत्स्यजीविनः प्रभातसमये कुत्र आगत्य मत्स्यसंक्षयं करिष्यन्ति? मत्स्यजीविनः प्रभातसमये सरोवरम् आगत्य मत्स्यसंक्षयं करिष्यन्ति। कुत्र एकं क्षणम् अपि निवासं कर्तुं न उचितम्। सरोवरे एकं क्षणम् अपि स्थातुम् अर्थात् निवासं कर्तुं न उचितम्। सरोवरे कदा एकं क्षणम् अपि स्थातुम् अर्थात् निवासं कर्तुं न उचितम्। सरोवरे साम्प्रतम् अर्थात् तत्कालम् एव एकं क्षणम् अपि स्थातुं न उचितम्। सरोवरे एकं क्षणम् अपि स्थातुं
किमर्थम् अनुचितम्? सरोवरे एकं क्षणम् अपि स्थातुम् अनुचितम्, यतः प्रातः एव मत्स्यजीविनः सरोवरम् आगत्य मत्स्यानां नाशं करिष्यन्ति। अधुना वयं श्लोकं पठामः। विद्यमाना गतिः येषा मन्यत्रापि सुखावहा, तेन पश्यन्ति विद्वांसो देहभङ्गं कुलक्षयम्। श्लोकस्य पदच्छेदं कुर्मः। विद्यमाना गतिः येषाम् अन्यत्र अपि सुखावहा, ते न पश्यन्ति विद्वांसः देहभङ्गं कुलक्षयम्। अधुना अन्वयं पश्यामः। येषाम् अन्यत्र अपि विद्यमाना सुखावहा गतिः, ते विद्वांसः देहभङ्गं कुलक्षयं न पश्यन्ति। अधुना शब्दार्थान् भावं च अवगच्छामः। विद्यमाना इत्यत्र विद् धातुः शानच् प्रत्ययः विद्यमाना इति आकारान्तः स्त्रीलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। गमनशीला इति भावः। गतिः इत्यत्र गति इति इकारान्तः स्त्रीलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम्। परिणामः अथवा परिणतिः इति आशयः। येषाम् इत्यत्र यद् इति दकारान्तः पुंलिङ्ग सर्वनाम शब्दः षष्ठी विभक्तिः बहुवचनम्। गतिशीलानाम् इति भावः। अन्यत्र अन्यस्मिन् स्थाने इति अर्थे अव्ययपदम् अस्ति। अपि इति अव्ययपदम्। सुखावहा सुखम् आवहति इति उपपद तत्पुरुष समासः। सुखदायिनी इत्यर्थः। ते इत्यत्र तद् इति दकारान्त पुंलिङ्ग सर्वनाम शब्दः प्रथमा विभक्तिः बहुवचनम्। ते विद्वांसः इति भावः। न इति निषेधार्थकम् अव्ययपदम्। पश्यन्ति इत्यत्र दृश् धातुः लट् लकारः प्रथमपुरुषः बहुवचनम् वर्तते, अर्थात् दर्शनं कुर्वन्ति। विद्वांसः इत्यत्र विद्वस् इति सकारान्तः पुंलिङ्ग शब्दः प्रथमा विभक्तिः बहुवचनं चास्ति। बुद्धिमन्तः इति भावः। देहभङ्गम् इत्यत्र देहस्य भङ्गः तम्। अत्र षष्ठी तत्पुरुष समासः शरीरविनाशम् इत्यर्थः। कुलक्षयम् इत्यत्र कुलस्य क्षयम् इति षष्ठी तत्पुरुष समासः कुलनाशम् अथवा वंशनाशम् इत्यर्थः। अधुना अवबोधनं कुर्मः। श्लोके ते इति सर्वनामपदं केषां कृते प्रयुक्तम्? श्लोके ते इति सर्वनामपदं विदुषां कृते प्रयुक्तम्। के न पश्यन्ति? ते विद्वांसः न पश्यन्ति। ते विद्वांसः किं न पश्यन्ति? ते विद्वांसः शरीरस्य नाशं कुलस्य क्षयं च न पश्यन्ति। कीदृशाः विद्वांसः देहभङ्गं कुलक्षयं च न पश्यन्ति? ये विद्वांसः अन्यत्र अर्थात् अन्येषु स्थानेषु सुखपूर्वकं स्थातुं स्थानं प्राप्नुवन्ति, ते विद्वांसः देहस्य नाशम् एवं च कुलस्य नाशं न कर्तुम् इच्छन्ति। श्लोके येषाम् इति सर्वनामपदं केभ्यः प्रयुक्तम्? श्लोके येषाम् इति सर्वनामपदं तेषां विदुषां कृते प्रयुक्तं, ये अनेकान् उपायान् विचिन्त्य स्वनाशं न इच्छन्ति। अग्रिमं वाक्यं पठामः। तदा कर्ण्य प्रत्युत्पन्नमतिः प्राह, अहो सत्यमभिहितं भवता, ममापि अभीष्टमेतत्, तदन्यत्र गम्यताम् इति। अधुना वयं शब्दार्थान् भावं च अवगच्छामः। तदा कर्ण्य इत्यत्र तत् आकर्ण्य इति विच्छेदः। तत् श्रुत्वा इति
भावः। प्रत्युत्पन्नमतिः इत्यत्र प्रत्युत्पन्नामतिः यस्य सः इति बहुव्रीहि समासः। मत्स्यस्य नाम। प्राह इत्यत्र प्र आह इति विच्छेदः। अत्र दीर्घसन्धिः अस्ति। अवदत् इति भावः। अहो अत्र चिन्तनात्मकम् अव्ययपदम्। सत्यमभिहितम् इत्यत्र सत्यम् अभिहितम् इति विच्छेदः, अर्थात् सम्यक् कथितम्। भवता इत्यत्र भवत् इति तकारान्तः सर्वनाम शब्दः तृतीया विभक्तिः एकवचनं वर्तते, अर्थात् अनागत विधात्रा इति आशयः। ममापि इत्यत्र मम अपि इति विच्छेदः। अत्र सवर्ण दीर्घसन्धिः अस्ति। अभीष्टमेतत् इत्यत्र अभीष्टम् एतत् इति विच्छेदः। अभीष्टम् इति अभि उपसर्गः इष् धातुः क्त प्रत्ययः च अस्ति, यस्य वस्तुनः इच्छा अस्ति इति भावः। तदन्यत्र तत् अन्यत्र इति विच्छेदः। तर्हि अन्यस्मिन् स्थाने इति भावः। गम्यताम् इत्यत्र गम् धातुः यक् प्रत्ययः लोट् लकारः प्रथमपुरुषः एकवचनम्। गच्छतु अथवा प्रस्थानं करोतु इति भावः। इति एतत् अव्ययपदम् अस्ति। अधुना अवबोधनं पश्यामः। प्राह अर्थात् अवदत्। कः अवदत्? प्रत्युत्पन्नमतिः अवदत्। किं प्रत्युत्पन्नमतिः किञ्चित् श्रुत्वा अवदत्? आम्, प्रत्युत्पन्नमतिः किञ्चित् श्रुत्वा अवदत्। प्रत्युत्पन्नमतिः किं श्रुत्वा अवदत्? प्रत्युत्पन्नमतिः विद्यमाना गतिः येषाम् इति श्रुत्वा अवदत्। प्रत्युत्पन्नमतिः किम् अवदत्? प्रत्युत्पन्नमतिः अहो सत्यमभिहितं भवता, ममापि अभीष्टमेतत्, तदन्यत्र गम्यताम् इति अवदत्। प्रत्युत्पन्नमतिः सत्यमभिहितं भवता, ममापि अभीष्टमेतत्, तदन्यत्र गम्यताम् इति कं प्रति वदति? प्रत्युत्पन्नमतिः सत्यमभिहितं भवता, ममापि अभीष्टमेतत्, तदन्यत्र गम्यताम् इति अनागत विधातारं प्रति वदति। किं प्रत्युत्पन्नमतिः अपि अन्यत्र गन्तुम् इच्छति स्म? आम्, प्रत्युत्पन्नमतिः अपि अन्यत्र गन्तुम् इच्छति स्म। अत्र भवता इति सर्वनामपदम् कस्य कृते प्रयुक्तम्? अत्र भवता इति सर्वनामपदम् अनागत विधातुः कृते प्रयुक्तम्। अत्र मम इति सर्वनामपदम् कस्य कृते प्रयुक्तम्? अत्र मम इति सर्वनामपदम् प्रत्युत्पन्नमतेः कृते प्रयुक्तम्। अत्र एतत् इति सर्वनामपदम् कस्मिन् सन्दर्भे प्रयुक्तम्? अत्र एतत् इति सर्वनामपदम् अनागत विधातुः द्वारा कथितवचनानां सन्दर्भे प्रयुक्तम्। अधुना अग्रिमं वाक्यं पठामः। अथ तत् समाकर्ण्य उच्चैः विहस्य यद्भविष्यः उवाच, अहो भवद्भ्यां न सम्यग् मन्त्रितम् इति। किं वाङ्मात्रेणापि पितृपैतामहिकम् एतत् सरः त्यक्तुं युज्यते? अधुना वयं शब्दार्थान् भावं च अवगच्छामः। अथ इति अव्ययपदम्। तत् इत्यत्र तद् इति दकारान्तः नपुंसकलिङ्ग सर्वनाम शब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। तत् संवादम् इति भावः। समाकर्ण्य इत्यत्र सम् आ उपसर्गौ कर्ण धातुः ल्यप् प्रत्ययः श्रुत्वा इति भावः। उच्चैः इत्यत्र उच्च इति भावे प्रयुक्तम् अव्ययपदम्। विहस्य इत्यत्र वि उपसर्गः हस् धातुः ल्यप् प्रत्ययः
हसनं कृत्वा इति भावः। उवाच इत्यत्र वच् धातुः लिट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। उक्तवान्, कथितवान्, अवदत् इति भावः। अहो इति आश्चर्यबोधकम् अव्ययपदम्। भवद्भ्याम् इत्यत्र भवत् इति तकारान्तः सर्वनाम शब्दः तृतीया विभक्तिः द्विवचनम्, अर्थात् अनागत विधाता प्रत्युत्पन्नमतिभ्याम् इति आशयः। न इति निषेधार्थकम् अव्ययपदम्। सम्यग् इति अव्ययपदम् समीचीनम् इति अर्थः। मन्त्रितम् इत्यत्र मन्त्र धातुः क्त प्रत्ययः विचार विमर्शं कृतम् इति भावः। इति अव्ययपदम् अस्ति। किम् इत्यत्र किम् इति मकारान्तः नपुंसकलिङ्ग सर्वनाम शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वाङ्मात्रेणापि इत्यत्र वाचः मात्रेण इति विग्रहः। अत्र षष्ठी तत्पुरुष समासः कथनमात्रेण इति अर्थः। पितृपैतामहिकम् अर्थात् पितृपितामह परम्परा प्राप्तम्। पितुः पितामहस्य च सम्पत्तिः इति भावः। एतत् इत्यत्र एतद् इति नपुंसकलिङ्ग सर्वनाम शब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। सरः इति भावः। सरः इत्यत्र सरस् इति सकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम्। सरोवरः, तडागः, जलाशयः च। त्यक्तुम् इत्यत्र त्यज् धातुः तुमुन् प्रत्ययः त्यागं कर्तुम् इति भावः। युज्यते इत्यत्र युज् धातुः आत्मनेपदी लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। शोभते इत्याशयः। अधुना अवबोधनं कुर्मः। उवाच अर्थात् अवदत्। कः अवदत्? यद्भविष्यः अवदत्। यद्भविष्यः कथम् अवदत्? यद्भविष्यः उच्चैः विहस्य अवदत्। यद्भविष्यः उच्चैः विहस्य किम् अवदत्? यद्भविष्यः उच्चैः विहस्य अहो भवद्भ्याम् न सम्यग् मन्त्रितम् युज्यते इति अवदत्। अत्र तत् इत्यनेन कः अभिप्रायः? अत्र तत् इत्यनेन अभिप्रायः अस्ति अनागत विधातुः प्रत्युत्पन्नमतेः च वचनम् इति। यद्भविष्यः किं श्रुत्वा उच्चैः विहस्य अवदत्? यद्भविष्यः तत् अर्थात् अनागत विधातुः प्रत्युत्पन्नमतेः च वचनं श्रुत्वा उच्चैः विहस्य अवदत्। अत्र भवद्भ्याम् इति पदं काभ्यां प्रयुक्तम्? अत्र भवद्भ्याम् इति पदम् अनागत विधाता प्रत्युत्पन्नमति च इति अनयोः कृते प्रयुक्तम्। अनागत विधाता प्रत्युत्पन्नमतिभ्याम् कथं मन्त्रितम्? अनागत विधाता प्रत्युत्पन्नमतिभ्याम् सम्यक् न मन्त्रितम्। यद्भविष्यस्य दृष्ट्या किम् उचितं न अस्ति? यद्भविष्यस्य दृष्ट्या सरोवरस्य त्यागः उचितं न अस्ति। सरोवरः कीदृशः अस्ति? सरोवरः पितुः पितामहस्य च वासस्थलरूपेण अस्ति। किं वाङ्मात्रेणापि पितृपैतामहिकम् एतत् सरः त्यक्तुं युज्यते इत्यनेन कः अभिप्रायः अस्ति? अनेन अभिप्रायः अस्ति यत् कस्य अपि वचनं श्रुत्वा सरोवरस्य त्यागस्य निर्णयः उचितः न अस्ति। अग्रिमं वाक्यं पठामः। आयुः क्षयोस्ति चेत् अन्यत्र गतानामपि मृत्युः भविष्यति एव। अधुना वयं शब्दार्थान् भावं च अवगच्छामः। आयुः इत्यत्र आयुष् इति
षकारान्तः नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्। क्षयोऽस्ति इत्यत्र क्षयः अस्ति इति विच्छेदः। क्षयः अर्थात् नाशः। चेत् इत्यत्र यदि इति भावे प्रयुक्तम् अव्ययपदम्। अन्यत्र गतानामपि इत्यत्र अन्यत्र गतानाम् अपि इति विच्छेदः अस्ति। इत्युक्ते अन्यस्मिन् स्थाने गतानां जनानाम् अपि इति भावः। मृत्युः इत्यत्र मृत्यु इति उकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम्। जीवननाशः अथवा मरणम् इति अर्थः। भविष्यति इत्यत्र भूधातुः लृट् लकारः प्रथमपुरुषः एकवचनम्। एव इति निश्चयेन इति भावे प्रयुक्तम् अव्ययपदम्। अधुना अवबोधनं कुर्मः। किं भविष्यति? मृत्युः भविष्यति। मृत्युः कुत्र भविष्यति? मृत्युः कुत्र अपि भवितुं शक्नोति। केषां मृत्युः कुत्र अपि भवितुं शक्नोति? येषाम् आयुः नाशः यदि भाग्ये लिखितः एव अस्ति तेषां मृत्युः तत्र एव भवितुं शक्नोति यत्र ते गमिष्यन्ति। अन्यत्र गतानामपि इत्यनेन कः अभिप्रायः? अनेन अभिप्रायः अस्ति यत् येषां भाग्ये जीवनस्य अन्तकालः निश्चितः एव अस्ति तेषां मृत्युः तत्र अपि भविष्यति यत्र ते गमिष्यन्ति। अधुना वयं श्लोकं पठामः। उक्तं च अरक्षितं तिष्ठति दैवरक्षितं सुरक्षितं दैवहतं विनश्यति जीवत्यनाथोऽपि वने विसर्जितः कृतप्रयत्नोऽपि गृहे न जीवति। श्लोकस्य पदच्छेदं कुर्मः। अरक्षितं तिष्ठति दैवरक्षितं सुरक्षितं दैवहतं विनश्यति जीवति अनाथः अपि वने विसर्जितः कृतप्रयत्नः अपि गृहे न जीवति। अधुना श्लोकस्य अन्वयं कुर्मः। अरक्षितं दैवरक्षितं तिष्ठति सुरक्षितं दैवहतं विनश्यति अनाथः वने विसर्जितः अपि जीवति कृतप्रयत्नः गृहे अपि न जीवति। अधुना शब्दार्थान् भावं च अवगच्छामः। उक्तम् इत्यत्र वच् धातुः त प्रत्ययः उक्त इति अकारान्तः नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कथितम् इति भावः। अरक्षितं न रक्षितम् इति विग्रहः। अत्र नय तत्पुरुष समासः अस्ति। यस्य रक्षकः न अस्ति इति भावः। तिष्ठति इत्यत्र स्था धातुः लट् लकारः प्रथमपुरुषः एकवचनम्। स्थितः भवति इति भावः। दैवरक्षितम् इत्यत्र दैवेन रक्षितम् तृतीया तत्पुरुष समासः। यस्य रक्षकः दैवम् अर्थात् भाग्यम् एव अस्ति इति भावः। सुरक्षितम् इत्यत्र सु उपसर्गः रक्ष धातुः क्त प्रत्ययः सम्यक् प्रकारेण रक्षितम् इत्यर्थः। दैवहतम् इत्यत्र दैवेन हतम् इति तृतीया तत्पुरुष समासः। दौर्भाग्येन विनाशितम् इत्यर्थः। विनश्यति इत्यत्र वि उपसर्गः नश् धातुः लट् लकारः प्रथमपुरुषः एकवचनम्। विनाशः भविष्यति इति अर्थः। जीवति इत्यत्र जीव धातुः लट् लकारः प्रथमपुरुषः एकवचनम्। जीवनं प्राप्नोति इति भावः। अनाथः न नाथः इति अनाथः। अत्र नय तत्पुरुष समासः अस्ति। अर्थात् यस्य स्वामी न अस्ति इति भावः। अपि इति अव्ययपदम्।
वने इत्यत्र वन इति अकारान्तः नपुंसकलिङ्ग शब्दः सप्तमी विभक्तिः एकवचनम्। अरण्ये इत्यर्थः। विसर्जितः इत्यत्र वि उपसर्गः सृज धातुः क्त प्रत्ययः च अस्ति। त्यक्तः इति भावः। कृतप्रयत्नः इत्यत्र कृतः प्रयासः येन सह इति विग्रहः, यस्य कृते प्रयासः कृतः अस्ति इति भावः। गृहे इत्यत्र गृह इति अकारान्तः नपुंसकलिङ्ग शब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् स्वगृहे एव इति भावः। न इति निषेधार्थकम् अव्ययपदम् अस्ति। जीवति इत्यत्र जीव धातुः लट् लकारः प्रथमपुरुषः एकवचनं वर्तते। जीवनं प्राप्नोति इति भावः। अधुना अवबोधनं कुर्मः। तिष्ठति अर्थात् स्थितः भवति अथवा जीवति इति अपि भावः। किं तिष्ठति? अरक्षितम् अर्थात् यस्य कोऽपि रक्षकः न अस्ति सः अपि तिष्ठति। अरक्षितं कथं तिष्ठति? अरक्षितं देवानां रक्षाद्वारा अर्थात् भाग्येन रक्षितं तिष्ठति। सुरक्षितं विनश्यति इत्यनेन कः भावः? यत् यद्यपि सुरक्षितम् अस्ति तदपि तत् विनश्यति इति भावः। सुरक्षितं कथं विनश्यति? यदि भाग्ये विनाशः एव लिखितः तर्हि सुरक्षितम् अपि विनश्यति। कः जीवति? अनाथः जीवति। अनाथः कथं जीवति? यदि भाग्ये जीवनं लिखितम् एव अस्ति तर्हि वने त्यक्तः अनाथः अपि जीवति। कः न जीवति? कृतप्रयत्नः अर्थात् यस्य रक्षणार्थम् अनेके प्रयासाः क्रियन्ते, परन्तु यदि तस्य भाग्ये जीवनं न अस्ति सः न जीवति। कृतप्रयत्नः कुत्र न जीवति? कृतप्रयत्नः गृहे अपि न जीवति। अग्रिमं वाक्यं पठामः। तदहं न गच्छामि। भवद्भ्यां यत् प्रतिभाति तत् कर्तव्यम्। अथ तस्य तं निश्चयं ज्ञात्वा अनागत विधाता प्रत्युत्पन्नमतिश्च निष्क्रान्तौ सह परिजनेन। शब्दार्थान् भावं च अवगच्छामः। तदहम् इत्यत्र तत् अहम् इति विच्छेदः, तर्हि अहम् इति भावः। न इति अव्ययपदम्। गच्छामि इत्यत्र गम धातुः लट् लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपम् अस्ति। गमनं करोमि इत्यर्थः। भवद्भ्याम् एतत् अनागत विधाता प्रत्युत्पन्नमतिः इति अनयोः कृते प्रयुक्तं सर्वनामपदम् अस्ति। यत् अत्र यथा इति भावे प्रयुक्तम् अव्ययपदम्। प्रतिभाति इत्यत्र प्रति उपसर्गः भा धातुः लट् लकारः प्रथमपुरुषः एकवचनम्। प्रतीयते इति अर्थः। तत् अत्र तथा इति भावे प्रयुक्तम् अव्ययपदम्। कर्तव्यम् अत्र क्री धातुः तव्यत् प्रत्ययः। करणीयं कार्यम् इति भावः। तस्य इत्यत्र तद् इति दकारान्तः पुंलिङ्ग सर्वनाम शब्दः षष्ठी विभक्तिः एकवचनम्। यत् भविष्यस्य इति भावः। तम् इत्यत्र तद् इति दकारान्तः पुंलिङ्ग सर्वनाम शब्दः द्वितीया विभक्तिः एकवचनम्। तादृशम् इति आशयः। निश्चयम् इत्यत्र निश्चय इति अकारान्तः पुंलिङ्ग शब्दः द्वितीया विभक्तिः एकवचनम्। संकल्पम् इति अर्थः। ज्ञात्वा इत्यत्र ज्ञा धातुः त्वा प्रत्ययः ज्ञानं कृत्वा इति भावः। अनागत विधाता अनागतस्य विधाता
इति षष्ठी तत्पुरुष समासः। मत्स्यस्य नाम प्रत्युत्पन्नमतिः प्रति उत्पन्नामतिः यस्य सः इति बहुव्रीहि समासः। इत्यत्र प्रत्युत्पन्नमति इति इकारान्तः स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मत्स्यस्य नाम निष्क्रान्तौ इत्यत्र निष्क्रान्त इति अकारान्तः पुंलिङ्गशब्दः प्रथमा विभक्तिः द्विवचनम्। गतवन्तौ इति आशयः। सः इत्यत्र मिलित्वा इति अर्थे प्रयुक्तम् अव्ययपदम्। परिजनेन इत्यत्र परिजन इति अकारान्तः पुंलिङ्गशब्दः तृतीया विभक्तिः एकवचनम्। बन्धुजनेन इति भावः। अधुना अवबोधनं कुर्मः। अहं न गच्छामि इति कः वदति? अहं न गच्छामि इति यद्भविष्यः वदति। अत्र भवद्भ्याम् इति पदं कयोः कृते प्रयुक्तम् अस्ति? अत्र भवद्भ्याम् इति पदम् अनागतविधातुः प्रत्युत्पन्नमतेः च कृते प्रयुक्तम् अस्ति। काभ्याम् यत् प्रतिभाति तथा कर्तव्यम्। अनागतविधातुः प्रत्युत्पन्नमतेः च कृते यत् प्रतिभाति तथा कर्तव्यम्। कौ गतवन्तौ? अनागतविधाता प्रत्युत्पन्नमतिः च गतवन्तौ। अनागतविधाता प्रत्युत्पन्नमतिः च केन सह गतवन्तौ? अनागतविधाता प्रत्युत्पन्नमतिः च परिजनेन सह गतवन्तौ। अनागतविधाता प्रत्युत्पन्नमतिः च किं ज्ञात्वा परिजनेन सह गतवन्तौ? अनागतविधाता प्रत्युत्पन्नमतिः च निश्चयं ज्ञात्वा परिजनेन सह गतवन्तौ। अनागतविधाता प्रत्युत्पन्नमतिः च कस्य निश्चयं ज्ञात्वा परिजनेन सह गतवन्तौ? अनागतविधाता प्रत्युत्पन्नमतिः च यत् भविष्यस्य निश्चयं ज्ञात्वा परिजनेन सह गतवन्तौ। अन्तिमं वाक्यं पठामः। अथ प्रभाते तैः मत्स्यजीविभिः जालैस्तं जलाशयम् आलोड्य यत् भविष्येण सह तत्सरो निर्मत्स्यतां नीतम्। अथ शब्दार्थान् भावं च अवगच्छामः। अथ एतत् पश्चात् इति भावे प्रयुक्तम् अव्ययपदम्। प्रभाते इत्यत्र प्रभात इति अकारान्तः नपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। प्रातः काले इति। तैः इत्यत्र तद् इति दकारान्तः पुंलिङ्गसर्वनामशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति। तैः मत्स्यजीविभिः इति भावः। मत्स्यजीविभिः इत्यत्र मत्स्यजीविन् इति नकारान्त पुंलिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति। मत्स्यैः जीविकोपार्जनकर्तृभिः इति भावः। जालैः तम् इति विच्छेदः। जालेन इति भावः। जलाशयम् इत्यत्र जलाशय इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। सरोवरम् इति भावः। आलोड्य इत्यत्र आ उपसर्गः लुड् धातुः ल्यप् प्रत्ययः अवगाहनं कृत्वा इति अर्थः। यत् भविष्येण इत्यत्र यत् भविष्येण इति विच्छेदः। यत् भविष्यः नाम मत्स्येन सहितम् इति भावः। सः सहित इति भावे प्रयुक्तम् अव्ययपदम्। सरः इत्यत्र सरस् इति सकारान्तः नपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। सरोवरः तडागः जलाशयः वा। निर्मत्स्यताम् निर्मत्स्य तल् इति विच्छेदः। मत्स्यहीनः इति भावः। नीतम् इत्यत्र नी धातुः क्त प्रत्ययः कृतम् इति आशयः। अधुना अवबोधनं कुर्मः।
तत्सरो निर्मत्स्यतां नीतम् इत्यनेन कः अभिप्रायः? तत्सरो निर्मत्स्यतां नीतम् इत्यनेन अभिप्रायः अस्ति यत् सरोवरः मत्स्यहीनः कृतः। मत्स्यजीविनः किं कृतवन्तः? मत्स्यजीविनः सरोवरं मत्स्यहीनं कृतवन्तः। मत्स्यजीविनः सरोवरं मत्स्यहीनं कदा कृतवन्तः? मत्स्यजीविनः सरोवरं मत्स्यहीनं प्रातः काले कृतवन्तः। मत्स्यजीविनः प्रातः काले सरोवरं कैः मत्स्यहीनं कृतवन्तः? मत्स्यजीविनः प्रातः काले सरोवरं जालैः मत्स्यहीनं कृतवन्तः। मत्स्यजीविनः प्रातः काले सरोवरं जालैः मत्स्यहीनं कथं कृतवन्तः? मत्स्यजीविनः प्रातः काले सरोवरं जालैः आलोड्य मत्स्यहीनं कृतवन्तः। मत्स्यजीविनः प्रातः काले सरोवरं केन सह मत्स्यहीनं कृतवन्तः? मत्स्यजीविनः प्रातः काले सरोवरं यद्भविष्येण सह मत्स्यहीनं कृतवन्तः। मित्राणि, चतुर्थः पाठः अत्र समाप्तः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।